हस्तयो धने वसन्तानि तन्मसि अस्मिन्मध्यन्नरेऽन्तरिक्षे भवादि नीलग्रीवाशिकण्ठाः सर्वाः क्षमाचराः नीलग्रीवाशिकण्ठाशिवतुम् रुद्रा उपश्रिताः ये वृक्षेषु षट्पिञ्जरा नीलग्रीवा निलोहिताः ये भूतानामधिपतयो विशिखासर्गपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पताम्पतिवक्षय ऐकभ्युदायभ्युदः ये दीर्घानि प्रचरन्ति सुगावन्तो निषङ्गिनः ये एकावन्तश्च भूयापुंसश्च दिशो रुद्रापितस्तिरे एषापुं सहस्रयोधने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये त्रिये शामन्नं भातो